श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुःपञ्चाशः सर्गः। नृगस्य कृकलासत्त्वप्राप्तिः। रामस्य भाषितं श्रुत्वा लक्ष्मणः परमार्थवित् उवाच प्राञ्जलिर्वाक्यं राघवं दीप्ततेजसम्। अल्पापराधे काकुत्स्था द्विजाभ्यां शापयीदृशः महान् नृगस्य राजर्षेः यमदण्ड इवापरः। श्रुत्वा तु पापसंयुक्तम् आत्मानं पुरुषर्षभ किमुवाच नृगो राजा द्विजौ क्रोधसमन्वितौ। लक्ष्मणेनैव मुक्तस्तु राघवः पुनरब्रवीत् शृणु सौम्य यथा पूर्वं स राजा शापवीक्षतः। अथाध्वनिगतौ विप्रौ विज्ञाय स नृगस्तदा आहूय मन्त्रिणः सर्वान् नैगमान् स पुरोधसः। तानुवाच नृगो राजा सर्वाश्च प्रकृतिस्तथा दुःखेन सुसमाविष्टः श्रूयतां मे समाहितैः। नारदप्रतिमावेतौ मम दत्त्वा महद्भयम् उभौ यातौ द्विजश्रेष्ठौ देवभूतौ अनिन्दितौ। कुमारोऽयं वसुर्नाम स देवोऽद्याभिषिच्यतां श्वभ्रं च यत् सुखस्पर्शं क्रियतां शिल्पिभिर्मम यत्राहं संशयिष्यामि शापं ब्राह्मणनिःसृतम्। वर्षघ्नमेकं श्वभ्रं तु हिमघ्नम् अपरं तथा ग्रीष्मघ्नं तु सुखस्पर्शं एकं कुर्वन्तु शिल्पिनः। फलवन्तश्च ये वृक्षाः पुष्पवत्यश्च या लताः विरोप्यन्तां बहुविधाः छायावन्तश्च गुल्मिनः। क्रियतां रमणीयं च श्वभ्राणां सर्वतो दिशं सुखमत्र वसिष्यामि यावत्कालस्य पर्ययः। पुष्पाणि च सुगन्धीनि क्रियन्तां तेषु नित्यशः परिवार्य यथा मे स्युः अध्यर्थं योजनं तथा। एवं कृत्वा विधानं सः सन्दिदेश वसुं तदा धर्मनित्यः प्रजाः पुत्रा क्षत्रधर्मेण पालय। प्रत्यक्षं ते यथा शापः द्विजाभ्यां मयि पातितः नरश्रेष्ठ सरोषाभ्याम् अपराधेऽपि तादृशे। मा कृथास्त्वनुसन्तापं मत्कृतेऽपि नरर्षभ कृतान्तः कुशलः पुत्रा येनास्मि व्यसनीकृतः। प्राप्तव्यान्येव प्राप्नोति गन्तव्यान्येव गच्छति लब्धव्यान्येव लभते दुःखानि च सुखानि च।
पूर्वे जात्यन्तरे वत्स मा विषादं कुरुष्वः। एवमुक्त्वा नृगस्तत्र सुतं राजा महायशाः श्वभ्रं जगाम सुकृतं वासाय पुरुषर्षभा। एवं प्रविश्यैव नृपस्तदानीं श्वभ्रं महारत्नविभूषितं तत् सम्पादयामास तदा महात्मा शापं द्विजाभ्यां हिरुषा विमुक्तम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 54 सर्गः।